नमः नानाविधपरिमलपत्रपुष्पपूजानि समर्पयामितः गोमहालक्ष्मीदेवताभ्यो नमो नमः तः आनन्दः धूपमाग्रापयामेव यज्ञेन यज्ञमयजन्तनेवाः तानि धर्माणि प्रथमान्यासन्न सेहनाकं महिमानः सुचन्ते यत्र भोर्वे साध्या सन्ति देवाः वनस्पतिरथोत्पन्ना गन्धाढ्यो गन्धमुत्तमः आग्रेय सर्वदेवानां धौपोऽयं प्रतिविशतां गोमहालक्ष्मीदेवतां आनन्दः धूपमाग्रापयामि दुपरीपानन्तरा गोमहालक्ष्मीदेवताभ्यो नमः ओं नमस्ते अस्तु महामाये शेते च सरपूजिते शङ्कुचक्रगदाहस्ते महालक्ष्मी नमोस्तुते गोमहालक्ष्मीदेवताभ्यो नमः गोमहालक्ष्मीदेवताभ्यो नमः आनन्दः धूपमाग्रापयामि धूपदीपानन्तरतः नैवेद्यार्थे ओं विश्वामित्राश्रीरपिता देवता गायत्री छन्दः गोमहालक्ष्मीदेवताभ्यो नमः अता नैवेद्यानि धृत्वा ओं विश्वामित्रार्षिहितपिता देवता रैवेः गायत्री छन्दः ओं भोर्भुवस्सवः यथा भागशः कदले फलमः नैवेद्यं नैवेद्यामि मध्ये मध्ये पाणि उत्तरापो समर्पयामि शुद्ध समर्पयामि आचमने आनन्तरपरिमलपत्रपुष्पाक्षतान्यं समर्पयामि तः शवन्मः गोमहालक्ष्मीदेवताभ्यो नमो नमः कर्पूरमङ्गलनीराजनदीपां धृत्वा गोमहालक्ष्मी दीपाति ओं पर्याप्य अनन्तरायाय सर्वश्रमाप्तिराष्ट्रमुत्तर्भवति सर्वस्याप्ते सर्वस्य नित्ये सर्वतेन मेनाग्नोते सर्वं जयते या देवी सर्वभूतेषु गोमहालक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः गोमहालक्ष्मी नमः मनसाभीष्टा प्रार्थनापूर्वक कर्पूरमङ्गलनीराजनं समर्पयामि अतः सुसयुते दिने दिने अभिवृद्धिरस्तु कुर्सलापट्टग्राममहाभक्तजनानां नानागोत्राणां नानानां रयस्याणां महालक्ष्मीदेवता सम्पूर्णानुग्रहता प्रसादफलसिद्धिरस्तु तदास्तु अतः शिवन्मः गोमहालक्ष्मीदेवता अनुग्रहता प्रसादफलसिद्धिरस्तु तथास्तु गोमहालक्ष्मीदेवताभ्यो नमः आनन्दः कर्पूरमङ्गलनीराजनं समर्पयामि देवतां रक्षां धारयामि मम रक्षां धारयामि मम रक्षां धारयामि नमस्करोमि ओं यज्ञेन यज्ञमयजन्तु देवाः तानि धर्माणि प्रथमान्यासन् सेहनागं महिमानः स्वचन्ते यत्र पूर्वे साध्या सन्ति देवाः गोमहालक्ष्मीदेवताभ्यो नमः आनन्दः कर्पूरमङ्गलनीराजनं समर्पयामि नीराजनानन्तरं परिमलपत्रपुष्पाक्षतान्यं समर्पयामि रक्षां धारयामि नमस्करोमि एल्लरू स्वामी पादत्तल पोट्टि नमस्कार स्वामी पादं तोट्टुकोंगा गोमहालक्ष्मी मुक्कोटि देवतलु इरुक्कुறாங்க நல்லா வேண்டிக்கோங்க பிரார்த்தனை பண்ணிக்கோங்க பாறை தொட்டு கும்பிட்டுக்கோங்க गोमहालक्ष्मी देवताभ्यो नमः पादार्पूर्वका क्षमापणनमस्कारां समर्पयामि गोमहालक्ष्मी देवताभ्यो नमः क्षमापणनमस्कारानन्तरा